भारतगौरवगाथा गङ्गायाः समुत्पत्तिः। रविवासरः तद्दिने इत्यतः सन्दीपचेमेल्योः विद्यालयस्य विरामः। अतः पितामहात् कथां श्रोतुं सायङ्कालपर्यन्तं प्रतीक्षा करणीया न आसीत् ताभ्याम्। यावत् देवनाथवर्यस्य पत्रिकापठनं समाप्तं तावता चेमेली हसन्ती आगत्य देवनाथवर्यस्य अङ्के उपविष्टवती। सन्दीपः अपि देवनाथवर्यस्य प्रकोष्ठम् आगत्य उपविष्टवान्। चमेल्याः इव सन्दीपस्य व्यवहारे बाल्यसहजं लौल्यं न दृश्यते स्म। देवनाथवर्यस्य पुत्रः कुमारः। सः कस्मिंश्चित् वाणिज्यकार्यालये कार्याधिकारी। भानुवासरमात्रे पुत्राभ्यां सह स्थातुं समयं प्राप्नोति स्म सः। सः अपि पितुः प्रकोष्ठं प्राप्य भवन्तौ पितामहेन सह युद्धं कर्तुम् उपस्थितौ इति भाति इति पुत्रौ अवदत् मन्दहासं प्रकटयन्। आम् ताता, ज्ञानं स्वायत्तीकर्तुम् एतत् युद्धम् इति अवदत् चमेली। किन्तु आवयोः ज्ञानस्वायत्तीकरणरूपात् प्रयत्नात् आतस्य ज्ञानभाण्डागारस्य न कापि हानिः। अतः एव अहम् अपि अत्र प्रवृत्तः इति अवदत् सन्दीपः। कुमारवर्यः बालयोः ज्ञानार्जनप्रवृत्तिं मनसा श्लाघमानः मन्दहासं प्रकटयन् देवनाथवर्यतः पत्रिकां प्राप्य ततः निर्गतवान्। इदानीं वयं गङ्गां स्पृशाम। सा किमर्थं पावनत्वेन परिगण्यते इत्येतं विषयं कथयिष्यामि इति भवता उक्तम् आसीत् इति उक्तवती चमेली। देवनाथवर्यः कथानिकरूपणम् आरब्धवान्। हिमालयः आप्राचीनकालात् गौरवपात्रम् अस्ति लोके। केचन विश्वसन्ति यत् तत्र अगोचरशक्तीनाम् उपस्थितिः सदा भवति इति। वस्तुतः हिमालयपरिसरः एव पृथक् लोकः इव, अथवा अनेके लोकाः सन्ति तत्र। अनेके लोकाः सन्ति तत्र इत्यस्य किं तात्पर्यं ताता? अपृच्छत् सन्दीपः। यत् भौतिकं जगत् दृश्यते तन्मात्रस्य एव अस्तित्वं भवति इति न। अस्माभिः द्रष्टुम् अशक्यस्यापि जगतः स्थितिः भवितुम् अर्हति एव। तस्य स्थित्यर्थं भौतिकप्रदेशस्य आवश्यकता न भवति। एकस्मिन् एव देशे काले च अनेकेषां लोकानां स्थितिः भवितुम् अर्हति। दर्शनं विना तेषाम् अस्तित्वं कथं ज्ञायते तात? पृष्टवती चमेली। भवती मम मनः किं द्रष्टुं शक्नोति? स्वमनः अपि द्रष्टुं न शक्नोति भवती। तथापि मनसः अस्तित्वं तु अनुभवगोचरं भवति एव। ऋषिमुनयः स्वस्य अन्तर्दृष्टिद्वारा अदृश्यस्य अपि लोकस्य अनुभवं प्राप्तुम् अर्हन्ति स्म। तादृशं विशिष्टं सामर्थ्यं भवति तेषाम्। पूर्वं कदाचित् भगवान् नारदः पृथिवीसञ्चारं समाप्य भगवतः विष्णोः आवासभूमिं गोलोकं प्रति गच्छन् आसीत्। एवं गमनसमये तेन हिमालयपरिसरः प्राप्तः। सः भौतिकं रूपं यथा तथैव सूक्ष्मरूपाणि अपि अभिज्ञातुं शक्नोति स्म। नारदः वीणापाणिः सन् सर्वदा नादोपासनमग्नः भवति इति भवन्तः जानन्ति एव खलु? सः सदा भगवतः विष्णोः कीर्तनं कुर्वन् भवति स्म। सङ्गीतप्रपञ्चे निमग्नः सः हिमालयस्य स्थूलं सूक्ष्मं च रूपं पश्यन् मन्दगत्या उपर्युपरि गच्छन् आसीत्। कौमुदीमयी रात्रिः सा।
उन्नतपर्वतमये परिसरे गच्छतः तस्य दृष्टिः एकत्र संलग्ना। तत्र सः सुन्दरान् कांश्चन आकारान् दृष्टवान्। नारदः गानं स्थगयित्वा तेषाम् आकाराणां सुसूक्ष्मपरिशीलने उद्युक्तः अभवत्। सः जानाति स्म यत् अत्र दृश्यमानाः आकाराः एते अलौकिकाः इति। अलौकिकजातयः अपि बहव्यः सन्ति खलु, अतः एते किञ्जातीयाः इति न अवगन्तम् तेन। सः तेषां समीपं गत्वा तान् नमस्कृत्य पृष्टवान्, महात्मनः के भवन्तः इति। तदा तेषु कश्चित् अवदत्, वयं गन्धर्वाः, वयं रागदेवताः, रागाणाम् आत्मरूपाः इति। नारदः लक्षितवान् यत् तेषु सर्वेषु अपि या काचित् विकृतिः अस्ति इति। केषाञ्चित् शरीरे क्षतचिह्नानि दृश्यन्ते स्म, पुनः केषाञ्चित् शरीरे कृष्णचिह्नानि आसन्। अन्येषां केषाञ्चित् शरीरं चर्मरोगग्रस्तम् आसीत्। एतद् दृष्ट्वा नारदः आश्चर्येण पृष्टवान्, किमर्थं भवन्तः क्षतग्रस्ताः, रोगग्रस्ताश्च इव लक्ष्यन्ते इति। तदा तेषु गन्धर्वेषु अन्यतमः अवदत्, यदा गायकः अहङ्कारेण व्यवहरन् रागेषु प्रीतिम् अप्रदर्शयन् स्वच्छन्दतया गायन् दोषान् करोति, यदा च वाद्यवादकाः शास्त्रशुद्धिम् अपालयन्तः दोषपूर्णतया वाद्यानि वादयन्ति, तदा तत्तद्रागसम्बन्धिनः गन्धर्वस्य आघातः भवति। तस्य शरीरे कापि विकृतिः उत्पद्यते। आबाहोः कालात् एवम् एव अनुवर्तमानम् अस्ति इति। गन्धर्वाणाम् एतादृशीम् गतिम् दृष्ट्वा नारदः नितराम् खिन्नः। प्रमादवशात् दोषं कुर्वन् अहम् अपि एतेषु कस्यचित् विकृतेः कारणम् अपि स्याम् इति चिन्तयन् सः लज्जितः अपि। क्षणकालं विचिन्त्य सः अपृच्छत्, मान्यवराः गन्धर्वश्रेष्ठाः, एतासां विकृतीनां निवारणार्थं किं कोऽपि उपायः नास्ति इति। कुतो न स्यात्, अस्ति एव। यदि वयं परिपूर्णं निर्दुष्टं सङ्गीतं श्रोतुम् अवकाशं प्राप्नुयाम, तर्हि अस्माकं क्षतिग्रस्तानि अङ्गानि दोषरहितानि भविष्यन्ति इति उक्तवन्तः गन्धर्वाः। परिपूर्णं सङ्गीतं श्रावयितुं को वा समर्थः? किम् एतद्विषये किमपि जानन्ति भवन्तः? इति पृष्टवान् नारदः। भगवान् शिवः एव परिपूर्णः गायकः, किन्तु सः अस्मन्निमित्तं किमर्थं वा गायेत्? अतः उपायं जानन्तः अपि वयं लाभं प्राप्तुं न शक्तवन्तः इति खेदेन अवदन् गन्धर्वाः। मान्याः अलं निराशया, भगवतः शिवस्य करुणा अपारा। सः यथा गायेत् तथा अहं कमपि उपायं करिष्यामि इति उक्त्वा ततः निर्गतवान् नारदः। गानार्थं विशेषानुरोधः करणीयः न अभवत् नारदेन, यतः शिवः प्रार्थनाश्रवणमात्रेण एव गानार्थं सिद्धः जातः। किन्तु सः अवदत्, श्रोतृषु एकः वा परिपूर्णश्रोता अस्ति चेदेव अहं गातुं शक्नोमि, न अन्यथा इति। परिपूर्णश्रोता कः अस्ति लोके? नारदः अपृच्छत्। परिपूर्णश्रोतारौ उभौ स्तः, तौ च ब्रह्मा विष्णुः च। भगवान् शिवः अवदत्। नारदः ब्रह्मविष्णोः समीपं गत्वा प्रार्थनां कृतवान्। तौ तु सन्तोषेण सङ्गीतश्रवणार्थं सिद्धौ जातौ। विरललभ्यं शिवसङ्गीतश्रवणभाग्यं को वा निराकुर्यात्? एतदनन्तरं सङ्गीतकार्यक्रमस्य दिनं निश्चितम्।
शिवस्य निवासस्थले कैलासे एव कार्यक्रमः व्यवस्थापितः। ब्रह्मा विष्णुः च कैलासम् आगतौ, गन्धर्वाः च उपस्थिताः। शिवः गानम् आरब्धवान्। कैलासपरिसरः नादमयः जातः। सर्वे देवाः देवताश्च विना शब्दम् आगत्य स्थितवन्तः। शिवः गायन् गानसमाधौ लीनः जातः। गन्धर्वाणां शरीरे उत्पन्नाः विकाराः क्रमशः अपगताः। भगवान् विष्णुः अपि सङ्गीतश्रवणे पूर्णतः निमग्नः जातः। अत्रान्तरे एका विलक्षणघटना घटिता। विष्णोः शरीरात् एकं प्रकाशमण्डलं द्रवीभूय प्रवाहरूपेण अग्रे अगच्छत्। ब्रह्मा एतत् दृष्टवान्। सः विष्णोः प्रवाहरूपं प्रकाशमण्डलं स्वकमण्डलौ सङ्गृहीतवान्। एषा घटना तदवसरे केनापि नाज्ञाता। सङ्गीतकार्यक्रमः समाप्तः। अनन्तरकाले ब्रह्मणा कमण्डलुतः उन्मोचितं प्रकाशमण्डलं नदीरूपेण स्वलोके प्रावहत्। तदनन्तरं भगीरथः तां भूलोकम् आनीतवान्। हस्तेन दिनपत्रिकां गृहीत्वा द्वारसमीपे स्थितः कुमारवर्यः अवदत्, आश्चर्यकरम् एतत् तात। भवता यदा कथाकथनम् आरब्धं तदा मया अपि पत्रिकापठनं परित्यज्य द्वारसमीपे स्थितम्। उपवेष्टव्यम् इत्यपि मया विस्मृतम्। गङ्गासम्बन्धे एतादृशी काचित् रोचिका कथा स्यात् इति मया न ऊहितम् आसीत् अपि इति। तदा देवनाथवर्यः अवदत्, वत्स, भवान् यदा बालः आसीत् तदा अहं शोधनकार्यादिषु निरतां निमग्नः भवामि स्म। अतः कथां श्रावयितुं समयम् एव न प्राप्नोमि स्म। तद्विषये महान् खेदः अस्ति मम। तस्य प्रायश्चित्तरूपेण एव भवत्पुत्रौ कथां श्रावयन् अस्मि इदानीम् इति। नाही तात, कथाश्रवणं प्रायश्चित्तरूपेण न। अस्मासु स्थितेन वात्सल्येन भवान् कथां श्रावयति, एवं ननु? अपृच्छत् चमेली। आस्तां तावत् सा चर्चा। कथाश्रवणोद्देशः यः कोऽपि भवेत् नाम फलं तु समानम्। अतः तां चर्चां स्थगयाम इति अवदत् देवनाथः। तात, गङ्गायाः एषा कथा प्रतीकात्मिका अस्ति इति भाति मम। युक्तं किल एतत्? कुमारवर्यः अपृच्छत्। युक्तमुक्तं भवता। विविधानि प्रतीकतत्त्वानि निहितानि सन्ति अत्र। भगवान् शिवः सर्वासां कलानां सङ्गीतनृत्यादीनां च अधिदेवता इति भाव्यते। सङ्गीतं तस्मिन् परिशुद्धरूपेण निवसति। विश्वे अभिव्याप्ताम् आन्तरङ्गिकीं समस्वरताम् अभिव्यञ्जयति सङ्गीतम्। सा च समस्वरता विषपरसतां विनाशयति। अतः एव गन्धर्वाः पुनः पूर्वतनं निरामयरूपं प्राप्तवन्तः। सङ्गीतशक्तेः अपूर्वं सामर्थ्यं चित्रितमस्ति अत्र। आम्, परिपूर्णः श्रोता सङ्गीतेन अभेदभावं प्राप्तुम् अपि शक्नोति। अतः तदवसरे तदीयं मनः सङ्गीततरङ्गाः इव तरङ्गयुक्ततां प्राप्तुम् अपि अर्हति। भगवान् विष्णुः तु अमर्त्यः। अतः गङ्गारूपेण तस्मात् निर्गतं तदीयं प्रकाशमण्डलं यदि मृतान् अपि उज्जीवयेत् तर्हि तत्र न किमपि आश्चर्यम्। अत्रान्तरे देवनाथस्य स्नुषा स्मारितवती यत् अल्पाहारः सिद्धः अस्ति इति। अतः सर्वे उत्थाय पाकशालां गतवन्तः।